तस्यै भगवतु अरहतु नमो तस्यै भगवतो अरहतो सम्मा सम्बुद्धस्स सम्मा सम्बुद्धस्स नमो तस्यै भगवतु अरहतु नमो तस्यै भगवतो अरहतो सम्मा सम्बुद्धस्स सम्मा धम्मं शरणं गच्छामि धम्मं द्वितीयम्पि बुद्धं शरणं गच्छामि द्वितीयम्पि बुद्धं शरणं गच्छामि द्वितीयम्पि धम्मं शरणं गच्छामि द्वितीयम्पि धम्मं शरणं गच्छामि द्वितीयम्पि संघं शरणं गच्छामि द्वितीयम्पि संघं शरणं गच्छामि द्वितीयम्पि बुद्धं शरणं गच्छामि द्वितीयम्पि बुद्धं शरणं गच्छामि द्वितीयम्पि धम्मं शरणं गच्छामि द्वितीयम्पि धम्मं शरणं गच्छामि द्वितीयम्पि संघं शरणं गच्छामि द्वितीयम्पि संघं शरणं गच्छामि पाणातिपाता वैर्मणि पाणातिपाता वेरमणि सिक्खापदं समाद्यं सिक्खापदं समादयामि आदिन्यदाना वैर्मणि आदिन्यदाना वेरमणि सिक्खापदं समाद्यं सिक्खापदं समादयामि कामेषु मिथ्याचारा वैर्मणि कामेषु मिथ्याचारा वेरमणि सिक्खापदं समाद्यं सिक्खापदं समादयामि मुसावादा वैर्मणि मुसावादा वेरमणि सिक्खापदं समाद्यं सिक्खापदं समादयामि सुरामेध मद्यपमादठानो सुरामेधमद्यपमादठानो वैर्मणि वेरमणि सिक्खापदं समाद्यं सिक्खापदं समादयामि बुद्धं नमो बुद्धं नमो धम्मं नमो संघं नमो